वक्रतुण्ड गणेश कवचम् आलिमहेश पुत्रो व्याध्वालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुतिः हैरम्भो रक्षतु घाणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुहृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जगनं पार्वतीपुत्रः सत्थिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादादौ दैत्यदर्पः एकदन्तो वृतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकः दिग्विदिक्षु च सिद्धिदः रुजतस्तिष्ठतु वापि जाग्रतः स्वपतूष्णतः चतुर्थीवल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्धूर्वया पूज्य विघ्नपम् राजा राजसुतो राजपत्नी मन्त्री कुलं चलम् तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्रः षडङ्गन्यासपूर्वकम् हुत्वा तदन्ते विधिवदष्टद्रव्यं पयोघृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः आलिमहेश पुत्रो व्याध्वालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुतिः हैरम्भो रक्षतु घाणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुहृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जगनं पार्वतीपुत्रः सत्थिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादादौ दैत्यदर्पः एकदन्तो वृतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकः दिग्विदिक्षु च सिद्धिदः रुजतस्तिष्ठतु वापि जाग्रतः स्वपतूष्णतः चतुर्थीवल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्धूर्वया पूज्य विघ्नपम् राजा राजसुतो राजपत्नी मन्त्री कुलं चलम् तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः
समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्रः षडङ्गन्यासपूर्वकम् हुत्वा तदन्ते विधिवदष्टद्रव्यं पयोघृतम् यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। आलिमहेशपुत्रो व्याज्भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुतिः हैरम्भो रक्षतु घाणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुहृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सत्थिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादादोदैत्यदर्पः एकदन्तो वृतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकः दिग्विदिक्षु च सिद्धिदः रुजतस्तिष्ठतु वापि जाग्रतः स्वपतूष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्धूर्वया पूज्य विघ्नपम् राजा राजसुतो राजपत्नी मन्त्री कुलं चलम् तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः। अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्रः षडङ्गन्यासपूर्वकम् हुत्वा तदन्ते विधिवदष्टद्रव्यं पयोघृतम् यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः। आलिमहेशपुत्रो व्याज्भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुतिः हैरम्भो रक्षतु घाणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुहृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः सत्थिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादादोदैत्यदर्पः एकदन्तो वृतः पातु पृष्ठे पातु गणाधिपः
पार्श्वयोर्मोदकहारो दिग्विदिक्षु च सिद्धिदः वृजतस्तिष्ठतु वापि जाग्रतः स्वपतूष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्धूर्वया पूज्य विघ्नपम् राजा राजसुतो राजपत्नी मन्त्री कुलं चलम् तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्रः षडङ्गन्यासपूर्वकम् हुत्वा तदन्ते विधिवदष्टद्रव्यं पयोघृतम् यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः आलिमहेश पुत्रो व्याध्वालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुतिः हैरम्भो रक्षतु घाणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धौ महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुहृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जगनं पार्वतीपुत्रः सत्थिनी पातु पाशभृत् जानुनी जगदानाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादादौ दैत्यदर्पः एकदन्तो वृतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकहारो दिग्विदिक्षु च सिद्धिदः वृजतस्तिष्ठतु वापि जाग्रतः स्वपतूष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्धूर्वया पूज्य विघ्नपम् राजा राजसुतो राजपत्नी मन्त्री कुलं चलम् तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नास्त्यत्र संशयः अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्रः षडङ्गन्यासपूर्वकम् हुत्वा तदन्ते विधिवदष्टद्रव्यं पयोघृतम् यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेशप्रसादतः इति गणेशरक्षाकरं स्तोत्रं सम्पूर्णम्।